दर्शनं देवदेवस्य दर्शनं पापनाशनं दर्शनं स्वर्गसोपानं दर्शनं मोक्षसाधनम् दर्शनेन जिनेन्द्राणां साधूनां वन्दनेन च न चिरं तिष्ठति पापम् छिद्रहस्ते यथोदकम् पीतरागमुखं दृष्ट्वा पद्मराग समप्रवम् नैकजन्म पापम् दर्शनेन विनश्यति दर्शनं जिनसूर्यस्य सूर्यस्य संसारधान्तनाशनम् बोधनं चित्तपद्मस्य समस्तार्थ प्रकाशनम् दर्शनं जिन चन्द्रस्य सद्धर्मामृतवर्षणम् जन्मदाहविनाशाय वर्धनं सुखवारिदे जीवादितत्त्वप्रतिदर्शकाय सम्यक्त्वमुख्याश्च गुणाश्रयाय देवाय दिगम्बराय देवादिदेवाय नमोचिनाय चिदानन्तेकरूपाय जिनाय परमात्मने परमात्मप्रकाशाय नित्यं शुद्धात्मने नमः अनन्तानन्त संसारा सन्तति छेदकारणम् जिनराजपदाम्भोजा स्मरणं शरणं मम अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष जिनेश्वर रक्ष रक्ष जिनेश्वर रक्ष रक्ष जिनेश्वर ओ परेष्ठी भगवान तेरी शक्ति ओ अंपरमेष्ठी भगवान तेरी महिमा प ॐ नमो हरिहन्ताणम् ॐ नमो श्री सिद्धाणम् ॐ नमो अरियाणम् ॐ नमो वजा साहुणं एष सो पञ्च नमोकारो स्वपणाशणो मङ्गलाणं च सविषम् पढमं हवै मङ्गलम् पढमं हवै मङ्गलम् रिहन्ताणं नमो सिधाणं नमु वायिर्याणं नमो वछायाणं नमो लोई स्वसाहनं नमो लोय स्वसाहनं सु पञ्चण मङ्गलानांश सर्वेशं पडममः वै मङ्गलं मङ्गलांश सर्वेशं पडममः वै मङ्गलम्